ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्णनाय नमः। ॐ पञ्चाननाय नमः। ॐ परब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ महाज्वालाय नमः। ॐ ज्वालामालिने नमः। ॐ महाप्रभवे नमः। ॐ निठलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्षाय नमः। ॐ प्रदापनाय नमः। ॐ महाधंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डगोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुणभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालदाय नमः। ॐ विकरालदाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वर्त्रकाय नमः। ॐ सिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कवये नमः। ॐ माधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ सर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्त्राय नमः। ॐ नागास्त्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धप्रदायकाय नमः। ॐ वज्रदंशाय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्दपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ वैशाखशुक्लभूतोद्धाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ दण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्गाय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगद्भालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपप्रदे नमः। ॐ परमात्मने नमः। ॐ परज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परन्धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ ಪ್ರಹ್ಲಾದಪಾಲಕಾಯ ನಮಃ। ಓಂ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹಾಯ ನಮಃ। ಜೀವನದಲ್ಲಿ ಧನ ಪ್ರವಾಹವನ್ನು ಕೊಡುವ ಈ ನರಸಿಂಹಸ್ವಾಮಿ 108 ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಸ್ತೋತ್ರವನ್ನು ನೀವೊಬ್ಬರೇ ಕೇಳಿದ್ರೆ ಸಾಕ? ನಿಮಗೆ ಗೊತ್ತಿರುವ ಎಲ್ಲರಿಗೂ ಶೇರ್ ಮಾಡಿ, ಈ ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಮತ್ತೊಂದು ವಿಡಿಯೋದಲ್ಲಿ ಸಿಗೋಣ. ಜಯ ಜಯ ಶಂಕರ, ಹರ ಹರ ಶಂಕರ.